सुव्योधानीति एकधा ब्रह्मण उपहरति एकथैव यजमान आजस्तेजो दधाति सुव्योधानीति एकधा ब्रह्मण उपहरति एकथैव यजमान आजस्तेजो दधाति सम्राजं च विराजं च भित्रेर्जातनो गृहे लक्ष्मीराष्ट्रस्तया मुखे तया मातकं द्रजामसि। सदस्यैरस्तो समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तो नित्यमङ्गलानि भवन्तु। तेजो नीराजनं चक्षुश्चक्षुश्चिरसि धारया। श्रीकनकमहालक्ष्मीदेव्यै नमः। वेदोक्तवर्णमन्त्रपुष्पाञ्जलिम् सुव्योधानीति एकधा ब्रह्मण उपहरति एकथैव यजमान आजस्तेजो दधाति सुव्योधानीति एकधा।